अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य देशत्रयस्य यात्रायै गच्छेत्। जॉर्डन, इथियोपिया, ओमान इत्येतैः देशैः सह स्यात् एकैकशः द्विपक्षस्तरीयः संवादः तस्य। क्षेत्रीय वैश्विकहितप्रकरणेषु अपि स्यात् तत्र युगपत् चर्चा। संसदः शीतकालिकं सत्रं प्रवर्तमानं। राज्यसभायाम् अद्य पुनरपि स्यात् निर्वाचनपरिष्कारपरा परिचर्चा। तत्रैव लोकसभायाम् अनुदानस्य अनुपूरकयाचनासु अपि स्यात् चर्चा। विनियोगविधेयकमपि पारितं स्यात्। भाजपा इत्येतस्य दलस्य नवीनं कार्यकारिणम् अध्यक्षं नितिन नवीनमालक्ष्य अद्य दलस्य मुख्यालये स्यात् तस्य अभिनन्दनसमारोहः। दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता कुर्यात् विशिष्य तदीयं स्वागतम्। ऑस्ट्रेलिया देशस्य बॉन्डी बीच इत्याख्ये स्थले जातनरसंहारस्य जायमाना सर्वतः निन्दा। मृतकानाम् आवृणितानां च सम्माने अद्य ऑस्ट्रेलिया देशस्य ध्वजः अस्ति अवतोलितः। अथ भारतेन प्रथमवारं स्क्वैश विश्वचषकप्रतियोगिता विजिता। ह्यः चेन्नईनगरस्य प्राङ्गणे क्रीडितायां निर्णायकस्पर्धायां भारतेन हाङ्काङ्ग् दलं पराभूतम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रभृति देशत्रयस्य यात्रायै गच्छेत्। जॉर्डन, इथियोपिया, ओमान इत्येतैः देशैः सह तदीयः एकैकशः द्विपक्षस्तरीयः संवादः भवेत्। तत्र क्षेत्रीय वैश्विकहितप्रकरणेषु अपि युगपत् चर्चा भवेत्। ध्यातव्यमस्ति यत् प्रथमं प्रधानमन्त्री जॉर्डन देशं प्रति गच्छेत्। प्रधानमन्त्रिणः यात्रा एषा तत्रत्य नरेशस्य निमन्त्रणम् आलक्ष्य प्रवृत्ता अस्ति। वस्तुतः भारतं जॉर्डन देशं च अन्तरा राजनयसम्बन्धानां 75 वर्षाणि पूर्यमाणानि सन्ति। जॉर्डन देशस्य यात्रायाः पश्चात् प्रधानमन्त्री ततः अन्यस्य देशद्वयस्य यात्रायै अपि गच्छेत्। राज्यसभायाम् अद्य पुनरपि निर्वाचनपरिष्कारपरा परिचर्चा स्यात्। तत्रैव लोकसभायाम् अनुदानस्य अनुपूरकयाचनासु चर्चा भवेत्। तत्र विनियोगविधेयकस्य अपि पारणं भवेत् इति समाकल्यमानम्। भाजपा इत्येतस्य दलस्य नवीनः कार्यकारी अध्यक्षः ख्यापितः जातः अस्ति। वस्तुतः नवीनं कार्यकारिणम् अध्यक्षं नितिन नवीनमालक्ष्य अद्य दलस्य मुख्यालये अभिनन्दनसमारोहः अपि अत्र निर्धारितः अस्ति। दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता तावत् विशिष्य तदीयं स्वागतं कुर्यात्। मेसी इत्येतदर्थम् आयोजितात् कार्यक्रमात् पश्चात् जातस्य विवादस्य कारणान्वेषणं प्रवर्तमानमस्ति। प्रकरणस्य एतस्य कारणान्वेषणार्थं संघटिता समितिः तत्र कोलकातानगरगतं सम्बद्धं प्राङ्गणं सम्प्राप्य अन्वेषणकार्यं प्रारब्धवती। एतस्याः समितेः प्रमुखः सेवानिवृत्तः न्यायाधीशः असीम रॉय इत्यसौ अस्ति। समितेः अन्ये च सदस्याः अपि प्रकरणस्य कारणान्वेषणार्थं तत्र प्राप्नुवन्। अत्र अवधेयमस्ति यत् मेसी इत्येतदर्थम् आयोजितस्य कार्यक्रमस्य अनन्तरं कोपं गतेन जनसम्मर्देन आसन्दिकादिकं ध्वस्तीकृतमासीत्। एतस्मिन् प्रकरणे कार्यक्रमस्य आयोजकान् आलक्ष्य आरोपाः अपि विहिताः सन्ति। पश्चिमबङ्गालराज्यस्य कोलकातानगरे लियोनेल् मेसी इत्येतदर्थम् आयोजिते कार्यक्रमे जाताम् अव्यवस्थाम् अथ वस्तुभ्रंशक्षेपणघटनाक्रमम् अभिलक्ष्य भाजपा इत्येतद्दलं टीएमसी इत्येतद्दलम् अथ ममता प्रशासनं च भृशम् आक्षेपदस्ति। भाजपा इत्येतस्य दलस्य नेता दिलीप घोषः आक्षिप्तवान् यत् टीएमसी इति दलं तत्सम्बद्धं राज्यप्रशासनं च एतस्य आयोजनस्य उपयोगं राजनीतिकलाभाय कृतवत् इति। असौ उक्तवान् यत् मेसी इत्येतस्य कार्यक्रमे यदपि जातं तत् पश्चिमबङ्गालराज्यस्य वैश्विकपरिदृश्ये अपमानमात्रमस्ति इति।
प्रियाः दर्शकाः, भारतीयज्ञानपरम्पराधृतः भारतीयसंस्कृतिख्यापनसहकृतः च विशिष्टः सुप्रभातम् इत्याख्यः कार्यक्रमः अस्मदीयवाहिन्यां सोमवासरात् शुक्रवासरं यावत् प्रातः 7 प्रसारितः भवति। यदीयप्रशंसा प्रधानमन्त्रिणा मोदिना अपि एक्स इत्याख्ये सामाजिकान्तर्जालपटले गतसप्ताहात् प्रभृति विशिष्यकृता अस्ति। संस्कृतज्ञानपरम्परायाः विद्वांसः तावत् एतत् सर्वं ज्ञायं मुदितमानसाः परिलक्ष्यमाणाः। रत्नदीपसदृशाः अस्माकं प्रियतमप्रधानमन्त्रिणः भारतदेशस्य मोदीमहाभागाः, तेषामपि अस्माकं प्राचीनभारतीयज्ञानपरम्परायाः विषये महती श्रद्धा, महान् विश्वासश्च वर्तते। तदनुसृत्य तैः यदुक्तं तत् सत्यं। प्राचीनभारतदेशे प्राचीनभारतीयज्ञानपरम्परा आधारीकृत्य तदानीन्तनसमाजः विश्वगुरुः अभवत्। तथैव इदानीमपि वर्तमानसमाजे यदि वयं तस्य प्राचीनभारतीयज्ञानपरम्परा विषयस्य प्रसारणं कुर्मश्चेत् आधुनिककालेपि आदर्शभूतजीवनं, नैतिकपूर्णं जीवनं, महोत्कृष्टवैज्ञानिकजीवनमपि वयं कर्तुं समर्थाः भवेम। अतः तत्र वयं दृष्टिं प्रसार्य प्राचीनभारतीयज्ञानपरम्परायाः प्रसारणं कुर्मः, तथैव तत्र विश्वासं प्रकटयामः, अस्माकं नित्यजीवने तस्य अन्वयनमपि कुर्मः। AI अर्थात कृत्रिम बुद्धिमत्ता इत्येतस्याः क्षेत्रे भारतेन वैश्विकस्तरे स्वकीया दृढा उपस्थितिः अंकिता अस्ति। स्टैनफोर्ड यूनिवर्सिटी इत्येतेन प्रवर्तितस्य नवीनविवरणस्य अनुसारं कृत्रिमबुद्धिमत्ता प्रतिस्पर्धायाः वैश्विकक्रमानुगुणं 30 देशानां सूच्यां भारतेन तृतीयं स्थानमाप्तमस्ति। यदि देशस्य प्रविधिगतक्षमताः भविष्यस्य च सम्भावनाः प्रदर्शयति। एतस्मिन् विवरणे तावदुक्तमस्ति यत् भारतस्य विशाले प्रतिभासमूहे तीव्रगत्या वर्धमाने प्रोन्नतिकरपारिस्थितिकीतन्त्रे कृत्रिमबुद्धिमत्तायां हि नीतिगतस्तरीया वर्धमाना सक्रियता भारतस्य बृहत्तमशक्तिः इति। नवीनोद्यमाधृताः प्रकल्पाः शैक्षणिकसंस्थानेषु नैजक्षेत्रेषु च कृत्रिमबुद्धिमत्ताधृतनवाचारान् सततं वर्धयन्तः सन्ति। विवरणस्य क्रमसूच्यनुसारेण संयुक्तराज्यामेरिकादेशः प्रथमे, चीनदेशः च द्वितीये स्थाने अस्ति। अथ भारतेन तु अनेकविकसितदेशान् पृष्ठीकृत्य शीर्षदेशत्रये स्थानम् अवाप्तमस्ति। वस्तुतः एषा उपलब्धिः दर्शयति यत् भारतं न केवलं AI अर्थात् कृत्रिमबुद्धिमत्तां स्वीकरोति, अपि तु वैश्विकप्रविधिगतनेतृत्वदिशि तीव्रगत्या इतोपि वर्धते इति। केन्द्रप्रशासनपक्षतः अनतिचिरमेव समुद्घुष्टं जातमस्ति यत् भारतस्य जनसञ्चारमाध्यमसम्बद्धम् अथ मनोरञ्जनोद्योगसम्बद्धं च जगत् अत्यन्तं वेगेन समेधमानमस्ति। प्राशासनिकाकलनानुसारेण 30-2000तमाब्दं यावत् जनसञ्चार मनोरञ्जनोद्योगसम्बद्धस्य जगतः विस्तारः $100 राशेः अपि नूनम् अधिकराशिसंयुतः भवेत्। यथायुगं व्यवह्रियमाणाः आङ्किकीयप्रविधयः, रचनात्मकप्रकल्पसम्पृक्ताः अभिनवाः अवसराः च एतत् क्षेत्रसमृद्धिम् इतोपि समेधमानाः सन्ति। वस्तुतः भारतस्य जनसञ्चारमाध्यमसम्बद्धम् अथ मनोरञ्जनोद्योगसम्बद्धं च जगत् प्रतिवर्षं प्रतिशतं 7 वृद्धिम् अवाप्नुवदस्ति। अथ 27-2000तमाब्दं यावत् एतस्य जगतः विस्तारः $300 संमितराशिः यावत् भविष्यति इति सबलम् अनुमीयमानम्। प्रशासनं मनुते यत् 30-2000तमाब्दं यावत् भारतदेशः न केवलं सामग्रीप्रस्तुतिपरः एव, प्रत्युत निखिलजगते नवसामग्रीणां बौद्धिकसम्पदायाः च प्रदाता इत्येवं ख्यापितः स्यात्। वस्तुतः जनसञ्चारमाध्यमसम्बद्धम् अथ मनोरञ्जनोद्योगसम्बद्धं च क्षेत्रं गत 10 वर्षेषु देशस्य अर्थव्यवस्थायां वृत्त्यवसरसर्जनदिशि अपि महत्त्वपूर्णं योगं प्रयच्छति इति अवधातव्यतथ्यम्। ऑस्ट्रेलिया देशस्य बोण्डी बीच इत्याख्ये स्थले यहूदी सम्प्रदायस्य हनुक्का इति पर्वणः प्रथमदिवसे आतङ्क्याक्रमणम् अभवत्। एतस्मात् ऑस्ट्रेलिया देशे जातनरसंहारस्य वस्तुतः सर्वतः निन्दा जायमाना अस्ति।
मृतकानाम् आवरणितानां च सम्माने अद्य तावत् ऑस्ट्रेलियादेशस्य ध्वजः अपि अवतोलितः अस्ति। एतदवसरे प्रधानमन्त्री नरेन्द्र मोदी सामाजिकसञ्चारपटले एक्स् इत्यत्र सन्देशं विलिख्य शोकमपि प्रकटितवान्। यूक्रेन देशस्य राष्ट्रपतिः जेलेन्स्की इत्यसौ बर्लिन् नगरे संयुक्तराज्य अमेरिकादेशस्य यूरोप महाद्वीपीयदेशानां च प्रतिनिधिजनान् सम्मिल्य शान्तिसम्बद्धेषु मूलभूतसिद्धान्तेषु चर्चां कुर्यात्। तस्य अनुसारेण यूक्रेनदेशाय सम्मानपरा शान्तिः अपेक्षिता अस्ति। अथ रशियादेशः यूक्रेनदेशे भविष्ये आक्रमणं न कर्तुं प्रभवेत् इत्येतदर्थम् आश्वस्तिः अपि अस्ति अपेक्षिता। जर्मनी देशः सप्ताहान्तयुद्धविरामविषये संयुक्तराज्यामेरिकादेशस्य यूक्रेनदेशस्य च दलयोः मध्ये समुपवेशनम् आयोजयेत्। सोमवासरे नाम अद्य राष्ट्रपतिः जेलेन्स्की इत्यसौ यूरोप महाद्वीपीयदेशानां नेतृभिः सह शिखरसम्मेलने सम्मिलितः भवेत्। असौ तावदितः पूर्वम् उक्तवान् यत् युद्धेन असम्बद्धजलपोतेषु आक्रमणं विधाय रशियादेशपक्षतः समस्तजगते साक्षात् समाह्वानं दत्तमस्ति। वस्तुतः अत्र ध्यानास्पदमस्ति यत् शुक्रवासरे रशियादेशेन यूक्रेनदेशस्य जलपोताश्रयणेषु आक्रमणं कृतमासीत्, यत्र तुर्कीयदेशस्य अपि जलपोतत्रयं क्षतिग्रस्तं जातमासीत्। यदि मॉस्को इत्येतत् पक्षतः जातायाः तर्जनायाः पश्चात् केभ्यश्चित् दिवसेभ्यः परम् अभवत्। प्रथितः पदकन्दुकक्रीडकः लियोनेल् मेस्सी इत्यसौ ह्यः मुम्बईनगरे वानखेडे क्रीडाङ्गणे क्रिकेट् क्रीडायाः अद्वितीयक्रीडकं सचिन तेन्दुलकरं सम्मिल्य तत्र उपस्थितानां सहस्रशः प्रशंसकानाम् अभिवादनं सविनयं सोत्साहं च स्वीकृतवान्। तत्र क्रीडाङ्गणे क्रीडाजगतः अद्वितीयक्रीडकद्वयस्य उपस्थित्या जनाः अतीव हृष्टाः दृष्टिं गताः। भारतेन प्रथमवारं स्क्वाश विश्वचषक प्रतियोगिता विजिता अस्ति। ह्यः चेन्नईनगरस्य प्राङ्गणे क्रीडितायां निर्णायकस्पर्धायां भारतेन हाङ्काङ्ग् दलं पराभूतम्, यत्र भारतस्य पक्षतः जोशना चिनप्पा इत्यनया हाङ्काङ्ग् दलस्य का यी ला इत्यसौ, ततः अभयसिंहेन एलेक्स् लाउ इत्यसौ, अथ च अनाहतसिंहेन तो मातो हो इत्यसौ पराभूतः। क्रिकेट् क्रीडायाः 20-प्रतिविंशति प्रारूपसमन्वितायां पञ्चस्पर्धा संवलितायां शृङ्खलायां भारत दक्षिण अफ्रीकादेशयोः मिथः ह्यः क्रीडिता तृतीया स्पर्धा भारतीयदलेन सप्रभुत्वं 7 विजिता। 18,100 धावनाङ्करूपं लक्ष्यमनुसरता भारतीयदलेन सरलतया 20,100 धावनाङ्काः समर्जिताः। स्पर्धायाः एतस्याः विशेषक्रीडकपुरस्कारं भारतीय तीव्रकन्दुकक्षेपकः अर्शदीप सिंहः अवाप्तवान्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।